नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः ॐ दशकम् अजामिलो अजामिलोपाख्यानम् अजामिलो नाम महे सुरपुरा चरन् विभो धर्मपथान् गृहाश्रमे गुरोर्गिराकानमेत्य दृष्टवान् सुधृष्टशीलाङ्कुलडामदाकुला स्वतः प्रशान्तोऽपि तदाहृताशय स्वधर्ममुत्सृज्यतया समारमन् अधर्मकारे दशमे भवन् पुनर्दधौ भवन्नामयुते सुतेर्तिम् समृत्युकाले यमराजकिङ्गरान् भयङ्गरास्त्रीनभिलक्षयन्भिया पुरामना त्वत्स्मृतिवासनाबलात् जुहावनारायणनामकं सुतम् दुराशयस्यापि तदास्य निर्गत त्वदीयदामाक्षरमात्रवैभवाद् पुरोभि पितुर्भवदीयपाश्रदा चतुर्भुजा मनोरमा अमुं च सम्पाश्य विकर्षतो भडान् विमुञ्जते इत्यारुदुर्बलादमी निवारितास्ति च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृते भो दण्ठनमस्ति पण्ठिता न निष्कृति किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा भवाशिरे श्रुतिस्मृतिभ्यां विहिता प्रदादय पुनन्दि पापं न वासना, अनन्दसेवा तु निगृन्दति त्वयि इति प्रभो त्वत्पुरुषा भवाशिरे अनेन भोजन्मसहस्रकोटिभिः कृतेषु पापेषुपि निष्कृति कृता यदग्रही नामभयाकुलो हरे इति प्रभो त्वत्पुरुषाभभाशिरे नृणामबुद्ध्यापि मुकुन्दकीर्तनम् दहत् यदौघान्महिमास्य तादृश यदाग्निरेधांसि यदौषधं गदान् इति प्रभो त्वत्पुरुषाभवाशिरे इति रितैर्याम्यभटैरपासृते भवद्भटानाञ्जगणेतिरोहिते भवत् स्मृतिं कञ्चनकालमाचरन् भवत्पदं प्रापि भवद्भटैरसं स्वकिङ्गरावेदनशङ्गितोऽयम त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यानशिशिक्षदुच्चकैः सदेव वातालय नाथ पाहि मा स्वतङ्ग्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यानशिशिक्षदुच्छकै सदेव वातालयनाथ पाहि मा हरे गुरुवायुरपाशरणम् सर्वत्र गोविन्दनाम Govinda, oh, Govinda. Oh,